एकदन्तं महाकायं लंबोदरगजाननं विघ्ननाशकरं देवं हेरम्बं प्रणमाम्यहम्। अयि विनायकप्रियाः संस्कृतसुरभारत्याः समुपासनरताः प्रियवीक्षकाः वार्तावल्याः अभिनवे तस्मिन् अंके स नमः अहं नारायणदत्तमिश्रः स्वागतं करोमि भवतां समेषाम्। प्रवाचकत्वेन नारायणदत्तमिश्रेण सह अत्र उपस्थितः अहं गवीशद्विवेदी अपि अभिवादये भवतः सर्वान्। गणपति प्रार्थना पुरस्सरं कार्यक्रमं समारभ्य दर्शकान् च अभिनन्द्य अधुना क्रमः अस्ति वार्तावल्याः प्रथमस्य केन्द्रज प्रभागस्य प्रस्तुतेः। एतस्मिन् च प्रभागे सर्वप्रथमं प्रस्तूयते एतदङ्कीयं सुमधुरं सुभाषितम्। गुरौ न प्राप्यते यत्तन् नान्यत्रापि हि लभ्यते गुरुप्रसादात् सर्वं तु प्राप्नोत्येव न संशयः। गुरु के द्वारा जो प्राप्त नहीं होता वह अन्यत्र भी नहीं मिलता। गुरु कृपा से निस्संदेह मनुष्य सभी कुछ प्राप्त कर ही लेता है। Whatever is not obtained from the Guru cannot be obtained from elsewhere. With the grace of the Guru, one indeed gets everything. गुरु महिमख्यापकं सर्वथा तथ्यं पथ्यं च परिबोधितवत् सुभाषितम्। सन्मार्गबोधकः भवति गुरुः यतः असौ जगतः सर्वविधं व्यापारं प्रदर्श्य कार्याकार्य विषये स्वयं निर्णयार्थं प्रेरयति। जगतः व्यापार वचनेन स्मृता अस्माकम् अग्रिमा प्रस्तुतिः यत्र वयं देश विदेशेषु घटितान् विविधोपक्रमान् वार्तारूपेण प्रदर्शयामः। आम्, ताः एव वार्ताः अत्र प्रवाहमय स्वरेण प्रस्तूयन्ते समेषाम् अवबोधाय। जम्मू कश्मीरे हरियाणा राज्ये च आयोजयिष्यमाणः निर्वाचनपरः प्रचारः तीव्रः सञ्जातः। सकलदलानां वरिष्ठनेतारः निर्वाचनप्रचारे सन्ति संलग्नाः। अत्र क्रमे प्रधानमन्त्री नरेन्द्र मोदी जम्मू संभागस्य डोडा स्थले जनसभां सम्बोधितवान्। जम्मू कश्मीरे 3 चरणेषु अथ हरियाणा राज्ये एकस्मिन्नेव चरणे मतदानानि अनुष्ठास्यन्ते। पेरिस पैरालम्पिक प्रतियोगितायां भव्य प्रदर्शनं कृतवन्तः भारतीय क्रीडकाः प्रधानमन्त्रिणं नरेन्द्र मोदिनं मिलितवन्तः। एतस्मिन् अवसरे प्रधानमन्त्री मोदी क्रीडकानां हि समेषां तदीय सफलताम् आलक्ष्य अभिनन्दनं कृतवान्। प्रधानमन्त्री उक्तवान् यत् समाजे दिव्याङ्गजनान् उद्दिश्य साम्प्रतिकः दृष्टिकोणविशेषः परिवर्तनीयः इति। देशे सोत्साहम् आचरितं गतः हिन्दी दिवसः। प्रधानमन्त्री नरेन्द्र मोदी देशवासिभ्यः हिन्दी दिवसस्य शुभकामनाः प्रदत्तवान्। हिन्दी राजभाषात्वेन 75 वर्षाणि प्रपूरितवती इति निधाय अथ राजभाषायाः हीरकजयन्तीमुपलक्ष्य नवदिल्लीस्थिते भारतमण्डपम् इत्यत्र द्विदिनात्मकस्य चतुर्थाखिल भारतीय राजभाषा सम्मेलनस्य समारम्भसत्रं केन्द्रीयः गृहमन्त्री अमितशाहः सम्बोधितवान्। विदेशमन्त्री डॉक्टर एस जयशंकरः सऊदी अरब जर्मनी स्विट्जरलैंड देशानां यात्रायाः अन्तिमचरणे स्विट्जरलैंड देशस्थे जिनेवा इत्यत्र अन्ताराष्ट्रिय संघटन प्रमुखान् सम्मिल्य विभिन्न हितविषयेषु चर्चां समाचरितवान्। तत्र हि विदेशमन्त्री विश्वस्वास्थ्य संघटनस्य महानिदेशकं डॉक्टर टेड्रोस इत्यमुना समम् अपि संवादं साधितवान्। दिल्ल्याः मुख्यमन्त्री अरविन्द केजरीवालः उच्चतमन्यायालयीय वादश्रवणात् परं कारागारात् मोचनादेशं प्राप्तवान्। तावत् सत्याम् आवश्यकतायाम् असौ न्यायालये उपस्थितः भूत्वा अन्वेषणे सहयोगं कर्तुम् उत्तरदायित्वं भजेत इति उच्चतमन्यायालय पक्षतः ख्यापितेषु निर्णयेषु अतिविशेषः। कोलकाता दुष्कर्म हत्यापरे प्रकरणे चिकित्सकानां कार्यपिधानम् अनुक्रमं प्रवर्तमानम्। चिकित्सकाः तावत् राष्ट्रपतिं प्रधानमन्त्रिणं च उद्दिश्य पत्रं लिखितवन्तः। प्रकरणे हस्तक्षेपार्थं च निवेदितवन्तः। ऋतुविज्ञान विभागेन पश्चिम बंगाल ओडिशा झारखंड राज्येभ्यः अतिवृष्टेः अनुमानपरा सञ्चेतना प्रकाशिता। तावत् उत्तराखण्ड राज्यं समेत्य सम्पूर्णे अपि उत्तरभारते जायमानया प्रचण्डवृष्ट्या दुष्प्रभावितमस्ति जनजीवनम्। संयुक्त राज्य अमेरिका देशे राष्ट्रपतिपदनिर्वाचन प्रसंगे रिपब्लिकन इति दलस्य प्रत्याशिः डोनाल्ड ट्रम्प इत्येषः उक्तवान् यदसौ डेमोक्रेटिक दलस्य प्रत्याशिन्या कमला हैरिस इत्यनया समं द्वितीयं राष्ट्रपतिपदसम्बद्धं वादं नैव समाचरिष्यति। सर्वेक्षणानुसारं वादमध्ये कमला हैरिस इत्येतस्याः भद्रं प्रदर्शनम् आसीत्। नवमः लद्दाख जांस्कर महोत्सवः सोल्लासं समाचरितं गतः। द्विदिनात्मके एतस्मिन् महोत्सवे सांस्कृतिक कार्यक्रमाणां माध्यमेन क्षेत्रस्य विभिन्न परम्पराः प्रदर्शितं गताः।
जगति प्रवर्तमानं नानाविधं कार्यजातम् अभिज्ञाय प्रवाहयुतस्वरेण च संस्कृतं श्रवणगोचरीकृत्य अधुना अग्रे सरामः। अवश्यं दर्शकाः जानन्ति एव भवन्तः यत् अनतिचिरम् एव राष्ट्रियशिक्षकपुरस्काराः प्रदत्तं गताः। तर्हि अविलम्बम् अवलोकयामः एतदाधृतमेव वृत्तविशेषम् अत्र। शिक्षा शिक्षकाः अथ च संस्कृतं नूनं हि त्रितयम् एतत् परस्परं संहतिं समवाप्य मानवजीवनस्य अभिन्नाङ्गत्वेन समुपकल्पितं। यतः शिक्षया ज्ञानकौशलमानवमूल्यादीनां समर्जनपुरस्सरं व्यक्तित्वविकासः सम्भवति। तदनु समाजाय च आप्यते सभ्यः सफलः नागरिकः। शिक्षां च प्रेरिकया शिक्षकोपस्थित्या एव वास्तविकं स्वरूपं प्रति प्रापयितुं शक्यते। अतः शिक्षकस्य अध्यापकस्य गुरोः वा महिमख्यापनं कुर्वन्ति साफल्यैकलक्ष्याः तद्दिशि सर्वथा सर्वात्मना च प्रयत्नशीलाः सर्वे। मैं मन से मानता हूं टीचर सर्वाधिक देश को बनाने में योगदान देने वाला ऐसा काम आपके पास है। आप देश बदल सकते हैं, जीवन बदल सकते हैं, आप सदी बदल सकते हैं। ये सामर्थ्य आपके अंदर होता है। शिक्षा शिक्षकादि संदर्भान् समाश्रित्य समग्र भारतीय वैचारिकक्रमे विशेषतः संस्कृतेः आधारभूतस्य संस्कृतस्य माहात्म्यं तदीय वैभवेन सह कः न्यक्कर्तुं शक्नुयात्। वस्तुतः शिक्षां शिक्षकं च समुन्नेतुं राष्ट्रपतिपक्षतः राष्ट्रियशिक्षकपुरस्काराः अपि प्रदीयन्ते, यत्र एतस्मिन् क्रमे 82 संख्याकाः शिक्षकाः पुरस्कृतं गताः। जो आपने इनोवेटिव एक्सपेरिमेंट किया, सबने 82 पर्सनैलिटी को मैं देखता हूं, यह आपकी निजी प्रयास था। सिर्फ एक उसको नौकरी करके आपने काम नहीं किया। आप सबने अपना बेस्ट, शायद ये बेस्ट नहीं होना चाहिए, आपसे और बेस्ट आने का अपेक्षा। तावत् ऐषमः राष्ट्रिय शिक्षक पुरस्कारक्रमे संस्कृत शिक्षकद्वयम् अपि पुरस्कृतं गतं, यद् नूनम् आधुनिक शिक्षा क्षेत्राय अद्यतन संस्कृत शिक्षा प्रणाल्यै च सिद्धं विशिष्टम्। झारखण्डस्य विद्यालये अध्यापनरता डॉक्टर आशारानी इत्यसौ अथ केन्द्रीय संस्कृत विश्वविद्यालयीय भोपाल परिसरस्य शिक्षा विभागे संस्कृत शिक्षकान् प्रशिक्षयन् प्रोफेसर नीलाभ तिवारी इत्यसौ च आधुनिकता व्यावसायिकतादि समुपक्रमैः सह समग्र शिक्षा प्रणाल्यां संस्कृतस्थितेः अपि माहात्म्यदृशा न कथमपि ऊनम् इति एतद्विशेष पुरस्कारावाप्त्या साधितवन्तौ। अहं भावयामि यत् शासनेन संस्कृतक्षेत्रे जायमानानि परिवर्तनानि सम्यक् अवगम्य तेषां परिवर्तनानां कृते इदं सम्माननं दत्तमस्ति। भारतीयज्ञानपरम्पराम् अधिकृत्य प्राविधिकं शास्त्रम् अधिकृत्य च संस्कृतस्य प्रसाराय यानि अनुसन्धानकार्याणि मया कृतानि तेषां सर्वेषां कार्याणाम् इदं सम्माननम् अस्ति। संस्कृत सर्वेषां कृते आवश्यकम् अस्ति। संस्कृते भारतस्य एकता निहितमस्ति। भारतस्य संस्कारः संस्कृतभाषायां निहितमस्ति। सर्वेषां भारतीयानां कृते संस्कृत अध्ययनम् आवश्यकम् अस्ति। यथायुगं संस्कृतस्य कुशलाध्यापनपुरस्सरं छात्रान् शिक्षाप्रणालीं च आधुनिकीं सुप्रभावयितुं समुत्प्रेरयितुं च सर्वथा समेऽपि संस्कृतशिक्षकाः क्षमाः इत्येतदेव उत्कृष्टं लक्ष्यं प्रतिपादितं जायते राष्ट्रियशिक्षकपुरस्कारप्रदानादिभिः उपक्रमैः। नारायणदत्तमिश्र विहितं वार्तावलीवृत्तं DD न्यूज़। साधु सुष्ठु वृत्तम शुभा च वार्ता। विशिष्य संस्कृत शिक्षकाभ्याम अभिनंदनानि वार्तावली गणपक्षतः।
वार्तावल्याः प्रस्तुतिक्रमे अस्माकम् अग्रिमः प्रमुखः च प्रभागः अस्ति त्रिज्या नामधेयः। यत्र केनचित् संस्कृतविदुषा सह साधितं संवादं वयं प्रदर्शयामः। कः अस्ति एतस्मिन् अङ्के संवादाय आहूतः विद्वान् एते अवलोकयामः अत्र। नमस्कारः। वार्तावली कार्यक्रमस्य त्रिज्या प्रभागीये एतस्मिन् संवादक्रमे अद्य विशिष्टसंवादाय अस्माभिः सह समुपस्थितः अस्ति संस्कृतविद्वान् प्रसिद्धः संस्कृतकविः साहित्याचार्यः प्रोफेसर् भागीरथी नन्द महोदयः। नमस्कारः महोदय। नमो नमः। वार्तावली कार्यक्रमे भवतां साहित्यमयं स्वागतं समाचरामि। अनुगृहीतोऽस्मि। महोदय, आधुनिकसंस्कृतविद्वत्सु अन्यतमः संस्कृतक्षेत्रे साहित्यक्षेत्रे विशेषतः लब्धप्रतिष्ठः भवान्। संस्कृतक्षेत्रे संस्कृतमध्येतुं वा विशेषतः साहित्यमध्येतुं भवान् कथं रुचिमान् सञ्जातः? मम पितामहः मम पिता इति उभौ महान्तौ संस्कृतज्ञौ आस्ताम्। अहं यदा जातः ततः परं पितामहस्य सकाशे उपविश्य सुप्त्वा इति एवं प्रकारेण अहं संस्कृतस्य संस्कारं तेभ्यः गृहीतवान्। सः कालान्तरे संस्कारः फलीभूतः यादृशीं परिणतिं गतः सः सम्प्रति भवतामेव पुरस्तात्। अस्तु, बहु शोभनं। महोदय, साहित्यविषयस्य विशेषज्ञः भवान्। प्रायः 30 वर्षेभ्यः संस्कृतसाहित्यं पाठयति। साहित्यं पाठयितुं पठितुं च तेषाम् अवधानयोग्यानां सर्वाधिकमहत्त्वपूर्णानां विधीनां विषये भवान् किं चिन्तयति? साहित्ये प्रयुक्ताः शब्दाः अभ्यन्तरे कमपि अर्थविशेषं क्रोडीकृत्य एव प्रयुक्ताः भवन्ति। अतः तेषामेव अर्थानां तेभ्यः शब्देभ्यः आकलनं केवलम् अत्यन्तं कौशलेन कारयितुं शक्यते। कथम्? अस्माकं समासाः सन्धयः एवं काले एव प्रयुक्ताः शब्दाः तेषामेव वस्तुतः विशेषतः अध्ययनं भवेत्। अध्यापकः यदा अध्यापयति तदानीं तस्य मनसि इदमेव अवश्यम् आगच्छेत् यत् कविना प्रयुक्तः अयं शब्दः अवश्यमेव विशिष्टं अर्थान्तरं प्रस्तौति। तदर्थम् अस्माकं दण्डान्वयविधिः, खण्डान्वयविधिः एवं च व्याख्याविधिः, पुनः व्याख्यायाः व्यासविधिः इति अनेके विधयः वर्तन्ते। साहित्ये प्रयुक्ताः शब्दाः केवलम् एकस्मै अर्थाय एव प्रयुक्ताः न भवन्ति, प्रत्युत अनेके अर्थाः एकस्मादेव शब्दात् परापतन्ति। तेषामेव अर्थानाम् अवबोधनाय यतेत साहित्यस्य अध्यापकः, तानेव अर्थान् बोद्धुं यतेत साहित्यस्य छात्रः। महोदय, तावत् साहित्यं समाजस्य दर्पणमिति लोकोक्तिः प्रसिद्धा अस्ति। आम् आम्। भारतीयसमाजे संस्कृतसाहित्यं, विशेषतः संस्कृतसाहित्यनामकं दर्पणं कथं भारतस्य उत्कर्षाय योगदानं कर्तुम् अर्हति? अस्माकं संस्कृतस्य यत् साहित्यम् आवेदात् आरभते तदानीमपि समाजः आसीत्, तत्रापि सामाजिकाः विषयाः उपस्थापिताः। अनन्तरं कालिदासादयः, नैषधकार श्रीहर्षादयः इति एवं परस्तात् आगताः कवयः समाजं नाम लोकम् उपस्थापितवन्तः स्वस्वकाव्येषु। इदानीमपि संस्कृतस्य कवयः, संस्कृतस्य साहित्यिकाः प्रत्यग्रं विषयम् आधृत्य काव्यानि रचयन्ति। यथा विभाजनविभीषिकाम् आधृत्य अहं स्वकीयम् एकं पद्यम् इदानीं श्रावयितुम् इच्छामि। अवश्यं। सुता परिणया हृते कनककङ्कणे दर्शयन् शुतस्य लघुकन्दुकं करतले परामृश्य च
पिता विलपति व्रणांकित तनूर्विदीर्णो सुतो विभाजन विभीषिका क्षत विवर्धिका साम्प्रतम्। बहुशोभनम। सामाजिक परिदृश्यं प्रदर्शयितुं जनजागरणार्थं च संस्कृतकवीनां च अनेकेषां विषयाणां कवीनां च महद् योगदानम् अस्ति। अत्र एतेनैव सम्बद्धः मम अग्रिमः प्रश्नः आसीत् यत् भवान् अपि संस्कृतकविः, तर्हि भारतीयम् आधुनिकं समाजं परिस्थितिं वा भवान् कथं वर्णयति? पश्यन्तु, अस्माकं ये आधुनिकाः कवयः, लेनिन् इति नेतारम् आधृत्य अस्माकं रेवाप्रसाद द्विवेदी महोदयाः, तेपि स्वातन्त्र्यसम्भवम् इति महाकाव्ये तात्कालिकं विषयम् आधृत्य तात्कालिकं सामाजिकं परिदृश्य, नाम ह्यः किमपि समाजे अभवत् आचार्य राधावल्लभ त्रिपाठी महोदयैः इदानीमेव सद्यः महाकाव्यं प्रकाशितं, नाम यस्य महाकाव्यस्य वस्तु भवति तमिल्नाडु प्रदेशस्य किमपि तात्कालिकम् आधुनिकं विशिष्टं वस्तु, सौभाग्यनूपुरमिति महाकाव्यं। भाषा माध्यममात्रं, भाषा साधनमात्रं भवति। यदि कश्चन वदति यत् संस्कृते किमपि न भवति, तर्हि अस्य संस्कृतस्य भाषात्वं कथम्? अर्थात् संस्कृतं भाषान्तराणि इव एका भाषा, यया भाषया सम्प्रत्यपि अन्याभिः भाषाभिः यादृशं साहित्यं विरच्यते, संस्कृतेपि तादृशं साहित्यम् इदानीं प्रत्यग्रं विरच्यते इति मे मतिः। उदीयमानं भारतम् उत भारतस्य उत्कर्षार्थं भारतं कथम् उत्कर्षतां प्राप्नोति, एतस्मिन् विषये अपि कविता स्यात् तर्हि श्रोतुम् इच्छामि। भारतस्य उदयं संयोजयन् अहम् एकं पद्यं यद् रचितवान् तदेव श्रावयामि। अम्भोधे स्थलमज्जिता हिमगिरेः शृङ्गे निषन्ना वयं मुक्ताकाश विहार बुद्धिशबलाः पातालविष्टा वयं नाना कौशलतो रिमर्दन पराण्यस्त्राहितास्मो वयम्। अस्तु, बहुशोभनं। संस्कृत संगीत इति विधाद्वये अपि भवतः अत्र विशेषज्ञता दृश्यते। महोदय, संस्कृत साहित्यं पठद्भ्यः छात्रेभ्यः भवतः अन्ते कः सन्देशः भविष्यति, महत्त्वपूर्णः सन्देशः? वस्तुतः अस्माभिः सर्वैः इदं ज्ञायते, छात्राणाम् अध्ययनं तपः। छात्राः अध्ययनं कुर्युः। छात्राः नाम छात्रस्य लक्षणं भवति अध्ययनत्वं छात्रत्वं। केवलं शब्दज्ञानेन, केवलं अर्थानां महारम्भेण अस्माकं साहित्यछात्राः भवितुं न शक्नुवन्ति। तत्र साहित्यम् अस्माकं कृते शिक्षयति औदार्यं। यदि अस्माकम् आत्मनः औदार्यं नास्ति, यदि विशदीभूत मुकुरवत् अस्माकं मनः न भवति, तर्हि तत्र न शब्दाः प्रविशन्ति, न च अर्थाः प्रविशन्ति, ततश्च जायमानः आनन्दः न प्रादुर्भविष्यति। अतः साहित्यछात्राणां कृते विशेषतः इदमेव ज्ञेयं भवति यत् सर्वं परित्यज्य केवलं काव्यात् लब्धम् आनन्दं प्राप्तुं शब्दज्ञानम्, अर्थज्ञानं, पुनश्च तत्र तत्र प्रयुक्तस्य शब्दस्य यः विशिष्टः अर्थः भवति तस्य ज्ञानम् इति एवं भूतानि अनेकानि उपादानानि आधृत्य यदा साहित्यछात्रः उपतिष्ठते, तर्हि तस्य साहित्य उत्कर्षः, साहित्यज्ञानं च अवश्यमेव परिवर्धिष्यते
नात्र संशयः। अस्तु महोदय, परम् एतदर्थं छात्राणां परिश्रमः तु आवश्यकः अस्ति एव, तादृशानां भवादृशानाम् आचार्याणाम् अपि महती आवश्यकता अस्ति महोदय। अत्र वार्तावली कार्यक्रमाय भवता समयः प्रदत्तः, एतदर्थं भवते भूरिशः धन्यवादः महोदय। नमस्कारः। धन्यवादः। नमो नमः। नमस्ते महोदय। शोभनः संवादः। संस्कृतेन सकल साहित्येन शोभते नूनं संवादोपक्रमः। कथं नहीं, यतः साहित्यं हि सकलं भवति रससिद्धं भावविद्धं च। आम् दर्शकाः, समयः साम्प्रतं समायातः अस्ति रससिद्धप्रस्तुतेः। रससिद्धत्वं प्रस्तोतुं च संस्कृतसङ्गीतनिर्झरीक्रमः अस्ति अस्माकम्। अत्र प्रस्तुत्यर्थं संस्कृतसङ्गीतविशेषः कः इति तावत् पश्यामः। एतया संस्कृतसङ्गीतप्रस्तुत्या सहैव समाप्यते वार्तावल्याः अद्यतनाङ्कः। अधुना अग्रिमाङ्कप्रस्तुतेः सज्जार्थं शुभकामना पुरस्सरं भवदीयाम् अनुमतिं कामयामहे वयम्। मेलिष्यामः अग्रिमे अङ्के इति विनिवेदयामः। तावद् भवतु मङ्गलं सर्वमङ्गलं च। नमो नमः।